श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। नीलांबरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मंदः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वांगं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलांबरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जंघे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदं यो
भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायु रारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमिरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रहकवचं। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौष्टिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्री शनिवज्रपञ्जरकवचम्। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी
गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायु रारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता
कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमिरक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रह कवचं ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्री शनिवज्रपञ्जर कवचम् ॐ अस्य श्री शनैश्वर वज्रपञ्जर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं
शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरिर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरु मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः। राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं
प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमिरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रह कवचं ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्री शनिवज्रपञ्जर कवचम् ॐ अस्य श्री शनैश्वर वज्रपञ्जर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः
स्कन्धो पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्रीराहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायु रारोग्यमात्मविजयं च हि तत्प्रसादात् श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः
हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रह कवचं ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्री शनिवज्रपञ्जर कवचम् ॐ अस्य श्री शनैश्वर वज्रपञ्जर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः
अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनंदनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरिर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरु मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः। राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायु रारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वांगं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं
सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रहकवचं ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रां धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्रीशनिवज्रपञ्जरकवचम् ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः
अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रहकवचं ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कंठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः
जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्री शनिवज्र पंजर कवचम् ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः नीलांबरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान्
सर्वान्नाशयते प्रभुः। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरुमे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः। राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनेमिति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रहकवचम्। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथयोष्टौष्टिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च
गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः। सचिरायुः सुखी पुत्रे रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारे नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्थेयं गुरुवङ्गनागमः। सर्वपापै प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। नीलांबरो नीलवपुः किरीटी गृधस्थित्रस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरिरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धो पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः। रां बीजं नमः शक्तिः स्वाहा कीलकं। राहुकृत पीडा निवारणार्थे धन धान्य
आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरुमे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः। राहुरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः। केतुर्देवता कं बीजं नमः शक्तिः। केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा। केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः। पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः। पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। उरु पातु महाशीर्षु जानुनेमिति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। श्रीनवग्रहकवचम्। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च। तिथयोष्टौष्टिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगास्य स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः। सचिरायुः सुखी पुत्रे रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात्।
दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः।